ನಮಸ್ಕಾರ ವೆಲ್ಕಮ್ ಬ್ಯಾಕ್ ಟು ಮೈ ಚಾನೆಲ್ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಭರಣಿ ನಕ್ಷತ್ರದವರು ವಿಷ್ಣು ಸಹಸ್ರನಾಮದ ಯಾವ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳಿಕೊಳ್ಳಬೇಕೆಂದು ತಿಳಿಸುತ್ತೇನೆ ಒಂದನೇ ಪಾದ ಸ್ವಯಂಭೂ ಶಂಭುರಾದಿತ್ಯ ಪುಷ್ಕರಾಕ್ಷ ಮಹಾಸ್ವನಃ ಅನಾದಿನಿ ದನೋಧಾತ ವಿಧಾತಾ ಧಾತುರುತ್ತಮಃ ಸ್ವಯಂಭೂ ಶಂಭುರಾದಿತ್ಯ ಪುಷ್ಕರಾಕ್ಷ ಮಹಾಸ್ವನಃ ಅನಾದಿನಿ ದನೋಧಾತ विधाता दातोरुत्तमः स्वयंभूः शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिमिधाता विधाता दातोरुत्तमः स्वयम्भूशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिमिदनोधाता विधाता दातोरुत्तमः स्वयम्भूः शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिमिदनोधाता विधाता दहातुरुत्तमः स्वयंभूशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिमिदनोधाता विधाता दहातुरुत्तमः स्वयंभूशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिमिदनोधाता विधाता दहातुरुत्तमः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः महास्मनः अनादिनिदनोधाता विधाता दातोरुत्तमः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः महास्मनः अनादिनिदनोधाता विधाता धातुरुत्तमः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः महास्मनः अनादिनिदनोधाता विधाता धातुरुत्तमः स्वयंभु शम्भुरादित्य पुष्कराक्षो महास्मनः अनादिनिदनो धाता धातुरुत्तमः भरणीनक्षत्र अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरोध्रुवः अप्रमेयो हृषीकेशः

अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरोध्रुवः अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरोध्रुवः अप्रमेयो हृषीकेशः

अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अप्रमेयो हृषीकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः पाद अग्राह्यशाश्वतः कृष्णो लोहिताक्षप्रतर्दनः कुब्दामा पवित्रं मङ्गलं परम् अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गलं परम् अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गलं परम् अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गळं परम् अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गळं परम् अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गळं परम् अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गलं परम् अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गळं परम् अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गळं परम् अग्राह्यशाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गळं परम् अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्तृककुब्दामा पवित्रं मङ्गलं परम् अल्कने पाद

ಈಶಾನ ಪ್ರಾಣದ ಪ್ರಾಣೋ ಜ್ಯೇಷ್ಠ ಶ್ರೇಷ್ಠ ಪ್ರಜಾಪತಿ ಹಿರಣ್ಯ ಗರ್ಭೋ ಭೂಗರ್ಭೋ ಮಾಧವೋ ಮಧುಸೂದನ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಭರಣಿ ನಕ್ಷತ್ರದವರು ಯಾವ ಶ್ಲೋಕಗಳನ್ನು ಹೇಳಿಕೊಳ್ಳಬೇಕೆಂದು ತಿಳಿಸಿದ್ದೇನೆ ಈ ವಿಡಿಯೋ ನಿಮಗೆ ಇಷ್ಟವಾಗಿದ್ದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಕಮೆಂಟ್ ಹಾಗೂ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡುವುದನ್ನು ಮರೆಯಬೇಡಿ ಧನ್ಯವಾದಗಳು